नारायणाखिल गुरो भगवन् नमस्ते सर्वत्र गोविन्द नाम गोविन्दा गोविन्द स्तम्भे घट्टयतु हिरण्यकशिपोः कर्णौ समाचूर्णयन् आघूर्णज्जगदण्ड कुण्ड घोरस्तवा भूद्रवः श्रुत्वायम् किल दैत्यराजहृदये पूर्वम् कदाप्यश्रुतम् कम्पः कश्चन सम्पपातचलितोऽप्यम्भोज भूविष्टरात् दैत्ये दिक्षु विसृष्टचक्षुषिमः संरम्भिणि स्तम्भतः संभूतं न नमनुजा न मनुजा कारम्बपुस्ते विभो किम् किम् भीषणमेतदद्भुतमिति व्युद्भ्रान्त चित्ते सुरे विस्फूर्जद्दवलोऽग्ररोम विकसत् वर्ष्मा समा जृम्भथाः तप्त सवर्ण प्रोत्कम्प प्र निकुम्बिताम्बरमहो जीयात वेदम् वपुः व्यातव्याप्त महादरी सखमुखम् खड्गोग्रवल् गन्महा जिह्वा निर्गम दंष्ट्रायुगोढामरम् उत्सर्पद्वलिभङ्ग ह्रस्वस्तवीयस्तर ग्रीवं पीवन दोषतोद्गत न ख क्रूरांशु दूरोल्भणम् व्योमो नमामि भवत तन्नारसिंहम् वपुः नूनम् विष्णुरयम् निहन्यमुमिति भ्राम्यद्गदाभीषणम् दैत्येन्द्रम् समुपाद्रवन्तमधृथाः दोर्भ्याम् पृथुभ्याममुम् वीरो निर्गलितो तड्गफलको गृह्णन् विचित्र व्यावृण्वन् व्यावृह्ण्वन् पुनरापपात भुवन ग्रासोद्यतम् त्वामहो भ्राम्यन्तम् दितिजाधमम् पुनरपि प्रोगृह्यदोभ्याम् जवात् द्वारेथोरु युगे निपात्य नखरान् व्युत्खाय वक्षो भुवि निर्बिन्दन्नधि गर्भ निर्भर गल पायं पायम् पायमुदैरयो बहु जगत् संहारि सिंहारवान् त्यक्त्वा तं हतमाशु रक्त सिक्तो न मद्वष्मणी प्रत्युत्पत्त्य समस्त चाखाद्यमाने त्वयि भ्राम्यद् व्यालोलशैलोत्करम् दुःस्थामवस्थाम् दधौ तावन् मांसवपाकरालवपुषम् घोरान्त्रमालाधरम् त्वामध्ये सभमिद्धरो समुषितम् दुर्वार गुर्वारवम् अभ्येतुम् न शशाक भुवने दूरे स्थिता भीरवः सर्वे शर्वविरिञ्च वासवमुखाः प्रत्येकमस्तोषत भूयोऽप्यक्षतरोषधाम्नि भवति ब्रह्माग्नया बालके प्रह्लादे पदयोर्नमत्यपभये कारुण्यभारकुलः शान्तस्त्वम् कर्मस्य मूर्ध्नि समधाः स्तोत्रैरथोद्घायतः तस्य कामधियोऽपि ते निथवरम् लोकाय चानुग्रहम् एवम् नाटित रौद्रचेष्टित विभो शीतापनीयाभिध श्रुत्यन्त स्फुटगीत सर्वमहिमन् अत्यन्त शुद्धा कृते तत्तादृङ्निखिलोत्तरम् पुनरः कस्त्वाम् परो लङ्घयेत् प्रह्लाद प्रिय हे मरुत्पुरपते सर्वा मया पाहि माम् प्रह्लाद प्रिय हे मरुत्पुरपते सर्वा मया पाहि मा प्रह्लाद प्रिय हे मरुत्पुरपते सर्वा मया पाहि मा नरसिंहमूर्तिकी जय प्रहलाद महाराज् की जय नमस्ते सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द